शुद्ध्युपास्यः इति प्रयोगस्य सिद्धेः दृष्टा आसीत्। पुनः इको यणचि इत्यस्मिन् सूत्रे इकारस्य स्थाने यकारः एव किमर्थं भवति, उकारस्य स्थाने वकारः एव किमर्थं भवति, ऋकारस्य स्थाने रकारः एव किमर्थं, ऋकारस्य च स्थाने लकारः एव किमर्थम् इति अस्माभिः ज्ञातम्। तो तत्र स्थानेन्तरतमः इति सूत्र सहकारेण इति परिभाषा सूत्रबलेन स्थानकृत आन्तर्यकारणात् इकारस्य स्थाने यकारः तथैव उकारस्य वकारः ऋकारस्य रकारः ऋकारस्य च लकारः भवति इति अस्माभिः ज्ञातम् आसीत्। तो एतावता अस्माकं किं रूपम् आगतं, तो सु ध य उपास्य, अस्माकं सु ध य उपास्य इति रूपम् आगतम् आसीत्। पुनः अस्माकं समक्षम् एकं शास्त्रम् उपस्थितं भवति, अनचि च इति शास्त्रम्। एतस्य चर्चा वयम् अद्य करिष्यामः इति मया उक्तमासीत्। तो पश्यामः तर्हि अनचि च इत्यस्मिन् सूत्रे पदद्वयम् अस्ति। किं किं पदमस्ति? अनचि इति एकं पदमस्ति, च इति अपरं पदम् अस्ति। अनचि इति सप्तम्येकवचनान्तं, पुनः च इति अव्ययपदम्। अस्तु, तो एवं प्रकारेण अनचि च। अत्र अस्मिन् सूत्रे अस्माभिः एतत् पठितम् आसीत्, सूत्रेषु अदृष्टं पदं सूत्रान्तरे अनुवर्तनीयं सर्वत्र इति अस्माभिः संज्ञाप्रकरणे एका पङ्क्ति पठिता आसीत्। तो सूत्रस्य अर्थक्रमे यानि पदानि अपेक्षितानि भवन्ति तेषां यदि उल्लेखः सूत्रे नास्ति चेत् सूत्रान्तरे तस्य अनुवृत्तिः करणीया भवति। तो अत्र अनचि च इत्यत्र अचोराभ्यां द्वे इति सूत्रेण पदद्वयम् आगच्छति, अचः पुनः द्वे इति। यरोनुनासिके नुनासिको वा इति सूत्रेणापि पदद्वयम् आगच्छति, यरः पुनः वा इति। तो एवं प्रकारेण अस्माकं पार्श्वे अनचि इति एकं पदम्, अचः इति अपरं पदं, द्वे इति अपरं पदं, च इति अपरं पदं, पुनः यरः वा इति पदम्। तो अस्य किञ्चित् अन्वयं कुर्मः। तो एवं कर्तुं शक्यते, अचः इति पञ्चम्येकवचनान्तं रूपम् अत्र। अचः पुनः यरः, एतत् प्रथमा बहुवचनान्तम् अस्ति। द्वे वा पुनः अनचि इत्यस्यापि वयम् इदानीं द्रक्ष्यामः। पुनः च अस्ति, एतस्य कश्चन क्रमः इदानीं करणीयः। तो एतावता अस्माकं पार्श्वे अचः इति पञ्चम्यन्तं पदं, यरः इति प्रथमान्तं पदं, पुनः द्वे इति द्वित्वबोधकं पदं, वा इति विकल्पबोधकं पदं। द्वित्वं किं भवति, विकल्पश्च किं भवति इति वयं चर्चयिष्यामः। पुनः अनचि इति सूत्रे एव पदमस्ति, च इति पदं च। तो अत्र किमस्ति, अचः इत्यत्र पञ्चमी वर्तते।
तो यथा सूत्रे सप्तम्यन्तं पदं दृष्ट्वा तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रम् आगच्छति, इति परिभाषा सूत्रम् आगच्छति, तथैव एकम् अपरमपि सूत्रमस्ति तस्मादित्युत्तरस्य। तो पञ्चम्यन्तं यत्र भवति तत्र तस्मादित्युत्तरस्य इति परिभाषा उपस्थिता भवति। तो निर्दिष्टे अव्यवहितस्य परस्य तत् कार्यं भवति। तो अत्र तस्मादित्युत्तरस्य इति सूत्रेण परस्य इति आयाति, उत्तरस्य अथवा परस्य। तो अचः इत्यस्य का अर्थः संजातः इदानीं? अचः इत्यस्य एतावता अर्थः जातः अचः परस्य। अचः परस्य। पुनः यरः अस्ति, तो यरः इत्यत्र परिवर्तनं न भविष्यति। अचः परस्य यरः द्वे वा द्वे अस्ति खलु, अत्र पदार्थद्वयं, द्वे इति पदेन पदार्थद्वयस्य बोधः अस्ति, अतः द्वे वा स्तः, अस्ति इति वयं प्रयुञ्ज्मः एकस्य पदार्थस्य कृते, पुनः अस्ति इत्यस्य द्विवचने स्तः इति भवति खलु, अतः अत्र स्तः इति क्रियायाः अध्याहारः। क्रियां विना प्रायः वाक्यप्रयोगः न भवति, अतः स्तः इति क्रियायाः अध्याहारः। इत्युक्ते वयं कुतश्चित् एतत् बोरो कुर्मः, स्वीकुर्मः। अचः परस्य यरः द्वे वा स्तः, पुनः अनचि इति अस्ति। तो अनचि इत्यत्र नय तत्पुरुष समासः। अनचि इत्यत्र कः समासः? नय तत्पुरुष समासः। नय तत्पुरुषः। अस्य विग्रहः भवति न अचि इति अनचि। कः विग्रहः भवति? न अचि अनचि। अस्तु, तो एतत् वयं किञ्चित् परिवर्तयामः। न च अचि एवम् अत्र लिखामः। न च अचि। अत्र च चकार इति अव्ययः अस्ति खलु। चकार इति अव्ययस्य तु इति अर्थः। कः अर्थः? तु इति अर्थः, न तु अचि। एवम् अर्थः भविष्यति। चकारस्तु अर्थः, बहुत्र चकारस्य तु अर्थः दृश्यते, न तु अचि। चकारस्तु अर्थः इति क्वचित् क्वचित् पङ्क्तिः अपि लिखिता मिलति। तो एवं प्रकारेण अस्माकम् एतावता सूत्रार्थः आगतः। अचः परस्य यरः द्वे वा स्तः न तु अचि इत्येव अत्र प्रायः अर्थः लिखितः वर्तते। तो इदानीम् अचः परस्य यरः कार्यं भवति। अचः परस्य यरः कार्यं भवति। अत्र कंडीशन पश्यामः वयम्। इत्युक्ते अचः अजव्यवहित परस्य यरः स्थाने, इत्युक्ते यरः द्वित्वं भवति, द्विरुच्चारणं भवति। द्वित्वम् इत्युक्ते द्विरुच्चारणं। द्वित्वं नाम द्विरुच्चारणं। अस्तु, द्विरुच्चारणं भवति। वा इति यः शब्दः शास्त्रे द्रक्ष्यते, वा इति शब्दः यत्र कुत्रापि भविष्यति, तस्य कः अर्थः? विकल्पः। तस्य अर्थः विकल्पः। विकल्पस्य कः अर्थः? इत्युक्ते एकवारं कार्यं भवति, एकवारं निर्दिष्टं कार्यं न भवति इति। इत्युक्ते यदुक्तम् अचः परस्य यरः अचः परस्य यरः
द्वे भवतः न तु अचि इति यदुक्तं तद् एकवारं भविष्यति एकवारं च न भविष्यति। अतः अचः परस्य यरो द्वे वा स्तः, वा इति विकल्पेन स्तः, एकवारं कार्यं भवति अपि एकवारं द्वित्वं भविष्यति और एकवारं द्वित्वं न भविष्यति। तेन द्वित्वरहितः अपि प्रयोगः शुद्धः और द्वित्वकृतः अपि प्रयोगः शुद्धः भवति। तो अत्र कंडीशन पश्यामः किम् अस्ति, अचः परस्य, अत्र तु अच भवेदेव, पुनः अजनन्तरं यर् प्रत्याहारस्थ वर्णाः भवेयुः। अस्य यरः एव द्वित्वं भवति, द्वित्वं, किन्तु अपरम् एकम् इतोपि दत्तं न तु अचि, अत्र यर् प्रत्याहारानन्तरम् अच् न भवेत्। अस्तु, एतत् अस्माकं सिचुएशन् आगतम्। तो अचः परस्य यरः, तो अत्र अचः अच् परे यर् इति यद् अस्ति स एव अस्माकं किं स्थानी भवति। तो एवं प्रकारेण अयम् अस्माकं स्थानी, आं वदन्तु, प्रश्नः एवं बोधः करणीयः। एतत् अस्माकं पार्श्वे बहूनि पदानि आगतानि खलु, यरो नुनासिके नुनासिको वा इत्यतः यर् इति वा इति आगतम्, एतत्तु अवगतं भवद्भिः। पुनः अचोरहाभ्यां द्वे इत्यतः अच इति द्वे इति च आगतं, तस्य अन्वयेन अस्माभिः अर्थः दृष्टः, यतोहि अचः इति पञ्चम्यन्तं पदम्, अतः तेन परस्य इति पदस्य तत्र योगः भविष्यति, तस्माद् इत्युत्तरस्य इति परिभाषाबलेन। एषा परिभाषा यदा आयास्यति तदा एतस्य विविक्तम् अर्थं वयं द्रक्ष्यामः, किन्तु तावत् पञ्चम्यन्तं यत् पदं भवति तस्मात् परे कार्यं करणीयम् इति अस्माभिः ध्येयम्। जैसे हमने सप्तम्यंत पद को देखकर उसके अव्यवहित पूर्व को कार्य किया था, वैसे ही हम पंचम्यंत पद को देखकर उसके अव्यवहित पर को कार्य करेंगे। तो अचः अस्ति, तो अच व्यवहित परस्य इत्यपि वक्तुं शक्यते, अथवा सामान्येन वदामः चेत् अचः परस्य, अचः परस्य यरः, अचः परस्य यरः इति अस्माकम् अस्ति स्थानीखण्डः। का खण्डः अस्ति? स्थानीखण्डः। अचः परस्य यरः किं कार्यं करणीयं? तो द्वित्वं करणीयम्। अचः परस्य यरः द्वे स्तः इति उक्तं खलु। अचः परस्य यरः, तो अच से परे जो यर, उसको हमको द्वित्व करना है, तो द्वित्वम अस्माकं आदेशः। पुनः न तु अचि इत्युक्ते उस यर के बाद यर प्रत्याहारानन्तरम अच प्रत्याहारस्थ वर्णः न भवेत्। तो ये अच प्रत्याहार का न होना जो कहा गया है, एतदेव किं भवति? अस्माकं निमित्तं भवति। तो अचः परस्य यरः द्वित्वं करणीयम्। इदानीम् अवबुद्धः वा? कश्चन प्रश्नः अस्ति इतोपि? कृपया वदन्तु। तो पश्यन्तु, अस्माकं शुद्ध्युपास्यः इति प्रयोगः निष्पन्नः आसीत्। अस्य लेखनम् एवं कर्तुं शक्यते अस्माभिः, सुधय उपास्यः। तो पूर्वम् एतद् वदन्तु, अचः परस्य, अच प्रत्याहारे के वर्णाः आगच्छन्ति वयं जानीमः। वदन्तु कृपया शीघ्रम्। ऐ औ। तो अचः परस्य यद् प्रत्याहारे के वर्णाः आगच्छन्ति?
य व र ल सत्यम यमंगण न न न ज ब हाँ सत्यम सत्यम य व र ल वदन्तु किमर्थं यर् प्रत्याहारः अस्ति खलु यण् नास्ति यर् महोदय शशशर् पर्यन्तं यर् प्रत्याहारः भविष्यति आम् प्रत्याहारेण अस्माभिः ज्ञेयं यर् प्रत्याहारः तत्र सम्यक् लेखनीय यतोहि अस्माकं संशयः न भवतु इदानीम् अहं किञ्चिदेव लिखितवती तो अच् प्रत्याहारानन्तरम् अत्र सु इत्यत्र अच् किम् अस्ति उ उ पुनः ध इति यर् प्रत्याहारे आयाति न वा आयाति कुत्र आयाति कृपया वदन्तु घ ढ ध पुनः शशशर् तु अनन्तरम् अस्ति तो ध इति यर् प्रत्याहारे आगच्छति एतत् अस्माकं यर् अस्ति पुनः एतत् अच् अस्ति तो यर् इति ध एवमेव त्यजामः यर् जातः एषः अचः परस्य यरः अच् से परे यर् को पुनः अचः परः यरः अस्ति खलु अचः परे यरः अस्ति अस्माकं ध तो एतस्य किं भविष्यति द्वित्वं भविष्यति किन्तु कदा भविष्यति यदा एतत् अच् यर् प्रत्याहारानन्तरम् अच् न भवतु अयं यकारः अच् अस्ति वा नास्ति खलु तो अच् न भवतु तो एतत् अपि अस्माकं पूर्णम् अस्माकं निमित्तमपि अस्ति पुनः स्थाने यादृशः अपेक्षते तादृशः स्थाने अपि अस्ति तो अचः परस्य यरः द्वित्वं विकल्पेन भविष्यति कथं द्वित्वं भविष्यति विकल्पेन द्वित्वं भविष्यति न तु अचि अच परे न भविष्यति इति तर्हि तो अत्र धकारस्य द्वित्वं भविष्यति तेन सु ध य उपास्य इत्येवं द्वित्वम् अनेन विधीयते तो एकस्मिन् पक्षे अयमपि प्रयोगः भविष्यति अपरस्मिन् पक्षे च एकधकार घटितः अपि प्रयोगः भविष्यति इदानीं स्पष्टम् अस्ति वा अत्र आं वदन्तु कृपया अत्र तकारस्य परे यकारः अस्ति अतः नहीं तत् अहं ज्ञापयामि इदानीं तो इदानीम् एतत् दृष्टवन्तः सूत्रार्थः अस्माकं स्पष्टं खलु सूत्रार्थः स्पष्टः न वा इति वदन्तु पूर्वं ततः परम् अनन्तरं चलामः वयं स्पष्टः अस्ति अर्थः खलु तो पुनः अनन्तरं चलामः सूत्रं विचारयामः किञ्चित् तो अनचि च इत्यत्र अनचि इति पदमस्ति अस्माकं पार्श्वे किं पदमस्ति अनचि न अचि इति अनचि न अचि इति अनचि अत्र अस्माकं संशयः भवति वा अनचि इति कथम् आगतं न अचि अस्ति तो नय समासे किं भवति पूर्वं न लोपः भवति न लोपो नयः इति सूत्रमस्ति किं सूत्रमस्ति नय इति सूत्रमस्ति तेन समासः भवति पुनः न लोपो नयः इत्यनेन न इत्यस्य लोपः भवति पुनः तस्मात् नुडचि लुप्त नकारस्य परस्य अचः नुडागमः भवति तो अचः नहीं एतत् अजादेः नुडागमः भवति तो टित् कितौ यस्योक्तौ न अचः एतत्
एतत् न इत्यत्र नकारस्य लोपः भवति। न इत्यत्र किं किम् अस्ति पूर्वं पश्यामः। एतत् न अस्ति, पुनः अ अस्ति। तो अत्र नकारस्य लोपः भवति चेत् अस्माकम् अ अवशिष्टं भवति। न लोपो नयः इत्यनेन नकारस्य लोपः जातः। पुनः अ अचि इति जातम्। अस्तु, अ अचि। पुनः अस्ति एकं सूत्रं तस्मान् नुडचि इत्युक्ते लुप्त नकारात् नयः परस्य। एतत् अयम् अ किम् अस्ति, नय अस्ति। लुप्त नकार वाले नय से परे अच को नुडागम होता है। लुप्त नकार वाला नय अस्माकम् अस्ति अकारः। पुनः अस्मात् परे अच अस्ति, अचि इत्यस्य अकारः। तो अस्य अचः नुडागमः भविष्यति। कः आगमः भविष्यति? नुट्। नुट् आगमः वयं दृष्टवन्तः आसन् खलु। तस्मिन् इत्यत्रापि वयं नुट् इति आगमं चर्चितवन्तः। तो अत्र नकारः अवशिष्टः भवति। तो एतत् मेलयामः चेत् अनचि इति रूपं निष्पद्यते। अस्तु, इदानीम् अनचि इत्यत्र निषेधः अस्ति। प्रतिषेधः निषेधः वा शब्दः उपयुज्यते शास्त्रे। कः शब्दः उपयुज्यते? प्रतिषेधः निषेधः वा। तो यत्र कुत्रापि नय समासः भवति तत्र निषेधार्थः भवति अथवा प्रतिषेधार्थः भवति इति उच्यते। तो अयं प्रतिषेधः द्विविधः भवति। नयः अर्थः कः? प्रतिषेधः निषेधो वा। एतत् किम् अस्ति? यद्यपि अस्माकं लघुकौमुदी पुस्तके एतत् न लिखितं, किन्तु वयं लघुकौमुदीं पठितवन्तः इति कृत्वा अस्माकम् एतत् संज्ञानं भवतु इति बहुनाम् अपेक्षा भवति। अतः अहम् एनं विषयम् अत्रापि चर्चयामि। एष विषयः प्रायः लघुशब्देन्दुशेखरः अस्ति एकः ग्रन्थः, तत्र विचारितः अस्ति। तो नयः अर्थद्वयं भवति। नयः सामान्येन अर्थः प्रतिषेधः निषेधः वा। इत्युक्ते वयं वदामः खलु न भवति, तो निषेधः क्रियते, निवार्यते। नहीं होता है, यही तो अर्थ होता है नय का। नय इत्युक्ते अ इति यद् दृश्यमानम् अस्ति अत्र तद् नय इत्यस्य द्योतकम् अस्ति। तो प्रतिषेधः निषेधः वा नयः अर्थः अस्ति। अयं पुनः द्विविधः भवति। निषेधः द्विविधः, प्रतिषेधः वा द्विविधः। तो अस्य कृते शब्दद्वयं प्रयुज्यते। पर्युदास प्रतिषेधः, पर्युदासः निषेधस्य एकः प्रकारः भवति पर्युदासः, अपरश्च प्रकारः भवति प्रसज्य प्रतिषेधः। प्रसज्य प्रतिषेधः। अस्तु, तो एका कारिका अस्ति अस्माकम्। अहम् उच्चारयामि केवलं, सामान्यार्थं च पश्यामः वयं। तो एतद् अस्ति नय द्वयौ समाख्यातौ इत्युक्ते नय द्वयौ कथितौ। नय इत्यस्य अर्थद्वयं कथितम् इति अस्य अर्थः। नय द्वयौ समाख्यातौ पर्युदास प्रसज्यकौ, पर्युदास प्रसज्य भेदेन नयः अर्थद्वयं कथितम्। नय द्वयौ समाख्यातौ पर्युदास प्रसज्यकौ। पुनः पर्युदासः कः, प्रसज्यश्च कः इति स्वयमेव कारिकायां लिखितं। पर्युदास सदृशग्राही, प्रसज्यस्तु निषेधकृत्। अस्तु, तो पर्युदासः यः भवति सः सदृशग्राही भवति। सदृशग्राही भवति इत्युक्ते सादृश्यं गृह्णाति। पुनः प्रसज्यः निषेधकृत्। यथा एकम् उदाहरणं पश्यामः। पर्युदासस्य उदाहरणमस्ति अब्राह्मणम् आनय इति। किञ्चित् शृणुमः, अवगमः भविष्यत्येव।
पर्युदासस्य उदाहरणं भवति अब्राह्मणम् आनय। इत्युक्ते ब्राह्मणं न आनेतव्यम् इति स्पष्टतया नोक्तम्। अस्य भावार्थः कः इत्युक्ते ब्राह्मणं न आनय इति नास्ति, अपि तु कः अर्थः अस्ति अब्राह्मणम् आनय इत्युक्ते ब्राह्मणं भिन्नं कंचन अन्यम आनय। हाँ, कि अब्राह्मण को लाओ, तो आनयन क्रिया का निषेध यहाँ नहीं है। आनयन क्रिया का निषेध नहीं है अब्राह्मणम आनय में। और अब्राह्मण ये जो है, यहाँ जो नय है अब्राह्मण, यहाँ पे जो नय के बाद जो पद होता है, ब्राह्मण इति पदम अस्ति नय इत्यनन्तरं, तो तस्यैव निषेधः करिष्यते, ब्राह्मणत्वस्य निषेधः करिष्यते, आनयन क्रियायाः निषेधः नास्ति अत्र। आनयनं तु कस्यचित् अवश्यं भावि, किन्तु ब्राह्मणः सः न भवेत् यः आनीयते, अर्थात जो लाया जाए वो ब्राह्मण ना हो। लाना तो है ही हमको किसी न किसी को, तो ब्राह्मण भिन्नम मनुष्यम आनय इति तस्यार्थः भवति। पुनः प्रसज्य प्रतिषेधस्य उदाहरणं पश्यामः। तो प्रसज्य प्रतिषेधस्य उदाहरणं स्वीकुर्मः। अनृतं न ब्रूयात्, अनृतं न ब्रूयात् अर्थात असत्यम न ब्रूयात्। हाँ, असत्य नहीं बोलना चाहिए। तो अत्र किं सत्यं वक्तव्यम् इति अस्माकम् आयाति खलु। अस्य भावार्थः तु असौ आयाति, किन्तु शब्दार्थं पश्यामः चेत् असत्यं न वद, मा वद, अनृतं मा वद इति वदामः चेत् वचनक्रियायाः निषेधः अस्ति, न वद। वचनक्रियायाः अत्र निषेधः क्रियते, पुनः असत्य इत्यस्य निषेधः न क्रियते। असत्यं न वद, न इत्यस्य अन्वयः क्रियया सह भवति। तो पर्युदास प्रसज्ययोः पूर्वं भेदः अस्माभिः अवगन्तव्यः। पुनः अत्र वयं द्रक्ष्यामः कः अत्र नय अर्थः स्वीकृतः। तो त्रयः भेदाः प्रायेण सामान्येन वा पर्युदास प्रसज्ययोः मध्ये भवति। तो पूर्वं पर्युदास प्रतिषेधे विधेः प्राधान्यं भवति, इत्युक्ते आनयन अब्राह्मणम् आनय इत्यत्र आनयन क्रियारूपी या विधिः अस्ति तस्य प्राधान्यं भवति। एवम् एव पर्युदास समासे सर्वत्र प्रायः विधेः प्राधान्यं भवति, किन्तु प्रसज्य प्रतिषेधे निषेधस्य प्राधान्यं भवति। एतत् वयं पश्यामः। पर्युदासः पुनः प्रसज्यः। अत्र विधेः प्राधान्यं भवति। पुनः अत्र किं भवति, अत्र निषेधस्य प्राधान्यं भवति। अस्तु, अत्र नय उत्तरे यत् पदम् अस्ति, नय उत्तरपदस्य निषेधः क्रियते। नय द्वारा उत्तर पदार्थस्य निषेधः क्रियते। अस्तु, यथा अब्राह्मणम् इत्यत्र नय के द्वारा कस्य निषेधः क्रियते, ब्राह्मणत्वस्य निषेधः क्रियते। ब्राह्मणस्य आनयनं न भवतु, किन्तु ब्राह्मणत्वस्य निषेधेन अब्राह्मणम् आनय इत्युक्ते मनुष्यम् आनय, ब्राह्मण भिन्नं मनुष्यम् आनय इत्यर्थः। तो नय द्वारा उत्तर पदार्थस्य निषेधः क्रियते, किन्तु अत्र नय द्वारा क्रियायाः निषेधः क्रियते। नय कस्य निषेधं करोति, क्रियायाः निषेधं करोति। अस्तु, पुनः तृतीयः अस्य भेदः भवति
यस्य निषेधः भवति इत्युक्ते पर्युदासे यस्य निषेधः तत् सदृशः गृह्यते, निषेध सदृशः गृह्यते, है ना, निषिद्ध सदृशः। यस्य निषेधः भवति तत् सदृशः पर्युदासे गृह्यते, किन्तु प्रसज्य प्रतिषेधे तत् सदृशः न गृह्यते एव, इत्युक्ते केवलं निषेधः एव क्रियते। अस्तु, एतावत् स्पष्टं वा? केवलं निषेधः क्रियते प्रसज्य प्रतिषेधे, पुनः सदृशस्य ग्रहणं न। अस्तु, इदानीं दृश्यते? अस्तु, एतावता पर्युदासप्रसज्ययोः भेदः अस्माकं स्पष्टः वा? आम्, अस्तु, मध्ये स्पष्टम् अस्ति। तो पर्युदासप्रसज्ययोः भेदः किमर्थं ज्ञापितः? यदि वयं वदामः अनचि इत्यत्र एतादृशः प्रतिषेधः, तु अस्माभिः एतदपि ज्ञातव्यं कि अपरः प्रतिषेधः अत्र किमर्थं न इत्यपि ज्ञातव्यं। तो पश्यन्तु, अत्र अनचि अस्ति, अनचि इत्यत्र कः प्रतिषेधः भवति इति चेत् अत्र प्रसज्य प्रतिषेधः भवति। प्रसज्य प्रतिषेधः अत्र नयः अर्थः। अत्र नयः कः अर्थः? प्रसज्य प्रतिषेधः। बहुत्र एतत् पृच्छन्ति अपि जनाः। तो अनचि इत्यत्र प्रसज्य प्रतिषेधः अस्ति, तो प्रसज्य प्रतिषेधे निषेधः एव भवति प्रधानः। तो न अचि इत्युक्ते अच् न भवतु। अस्य कः अर्थः? अचः परस्य यरो द्वे वा स्तः, किन्तु यर् प्रत्याहारानन्तरम् अच् न भवतु, अच् न भवतु इत्येव अस्य अर्थः। पुनः अच् प्रत्याहारातिरिक्तः वर्णः भवति न वा इत्यनेन प्रयोजनं नास्ति। तो सुधय उपास्य इत्यत्र यकारः अस्ति चेदपि भविष्यति, किन्तु यकारस्य स्थाने कश्चनापि वर्णः न भविष्यत् चेदपि द्वित्वम् अभविष्यत्। इत्युक्ते कि यहाँ न का जो प्रसज्य प्रतिषेध हम मानते हैं, प्रसज्य में हमने देखा कि निषेध की प्रधानता होती है, तो अच परे नहीं, अच परे नहीं, न तो अचि, अचि न भवतु, अच न भवतु नहीं, अचि न भवतु। तो अचि अच परे रहते न हो, बस यही अर्थ अनचि च का है। तो जैसे सुधय एतस्य स्थितिः किमस्ति, यहाँ पर अच से परे जो यर, उसके बाद अच परे नहीं है। अयम अच नास्ति, अच परे नहीं हो, बस यही कहता है। हल परे हो ये नहीं कहता ये। अगर यहाँ पर हम पर्युदास मानते तो यहाँ इसका अर्थ होता अच से भिन्न वर्ण परे हो, तो वो स्वतः ही हल परे मांगता है ना, तो इसका रहना जरूरी था। किंतु क्या होता है, जब हम प्रसज्य प्रतिषेध मानते हैं तो हमारा एक प्रयोग है वाक, शब्द है वाक, तो यहाँ अच हो जाता है हमारा अ, और यर प्रत्याहारे ककार आयाति नवा, यर प्रत्याहार में क आता है, कृपया बताएं। नहीं आता, नहीं आता, चिंतयित्वा वदन्तु। हाँ, यर् प्रत्याहारे शृण्वन्तु। हाँ, यर् प्रत्याहारे यतो हि वर्गस्य प्रथमः द्वितीयः तृतीयः चतुर्थः पंचमः पुनः शकारत्रयं यर् लव एतावन्तः वर्णाः आगच्छन्ति, तो ककारः अपि तत्र भवति। हाँ, यर् प्रत्याहारे ककारः आगच्छति। तो अच प्रत्याहारानन्तरं इत्युक्ते अचः परस्य यरः द्वित्वं भवति इति अस्माभिः उक्तं, किन्तु अनन्तरम् अच न भवेत्। तो अत्र अच अस्ति न वा?
ककारानन्तरम् अच् अस्ति वा? क के बाद अच है कोई? नास्ति। अच नहीं है यहाँ भी, हाँ नास्ति। कुछ भी नहीं है तो अच भी नहीं है, तो अत्रापि द्वित्वं भविष्यति। तो वाक् इति प्रयोगः अपि शुद्धः, पुनः वाक् इति द्वित्वघटितम् अपि द्वित्वघटितः अपि प्रयोगः भवति। यतोहि अनच् च इति विकल्पेन करोति, अतः एकवारं वाक् इति प्रयोगः अपि भवितुं शक्नोति, वाक् इति प्रयोगः अपि कर्तुं शक्यते, द्वयोः अपि शुद्धता। आं वदन्तु। फलकं न दृश्यते सम्यक्। इदानीं दृश्यते? आम्। तो पश्यन्तु, अत्र अनच् इत्यत्र प्रतिषेध प्रसज्य प्रतिषेध स्वीकारस्य अयं फलः भवति, अस्माकम् एतत् फलं भवति। इत्युक्ते अवसाने वर्णस्य यः अन्तः भवति है, अन्त्यस्य अवसानसंज्ञा भवति। अवसानसंज्ञा भवति प्रायः अन्त्यस्य। तो अवसाने ककारः अन्ते अस्ति इत्यस्य कृते वयं वदामः अवसाने ककारः अस्ति। तो इत्युक्ते अवसाने यः वर्णः, अन्ते यदा वर्णः, ततः परं किमपि नास्ति, तदापि द्वित्वं भविष्यति, किन्तु केवलम् अचः परे यर् अपेक्षितः भवति अस्माकं। जब हम प्रसज्य प्रतिषेध मानते हैं तो अच से परे यर को तब भी द्वित्व हो जाता है जब उसके बाद कोई भी वर्ण नहीं हो। अगर हम यहाँ पर्युदास ही मानते तो इसका अर्थ होता अज भिन्न अच सदृश वर्ण परे रहने पर, तो बाद में वर्ण का रहना जरूरी हो जाता। लेकिन यहाँ पर प्रसज्य प्रतिषेध है जिससे कि अवसान में भी द्वित्व हो जाता है, कोई वर्ण परे ना हो तब भी द्वित्व हो जाता है। यतो किमपि नास्ति चेत अच अपि नास्ति इति आयाति। पुनः एक और बात यहाँ है, यहाँ जो प्रसज्य प्रतिषेध मानने में एक और प्रमाण हम दे सकते हैं कि यदि पर्युदास स्वीकरणीय आसीत, अगर हमको यही स्वीकार करना था कि अज भिन्न अच सदृश वर्ण के परे रहते, अगर हमको ऐसा पर्युदास का अर्थ चाहिए होता तो हम सीधा हलिच कह देते। क्या सूत्र बना देते? हलिच, क्योंकि अच से भिन्न और अच के सदृश, अर्थात अच से भिन्न भी होना चाहिए किंतु वो अच सदृश वर्ण भी होना चाहिए। अच के वर्णत्व के सदृश उसमें वर्णत्व भी होना चाहिए, तो ऐसा हल ही होता है ना। तो हलिच कि अच से परे यर को द्वित्व होता है, हल परे रहते, ऐसा कह देते। पर इन्होंने ऐसा सूत्र तो नहीं कहा, इन्होंने कहा अच परे रहते नहीं। तो लाघवात अच अनचि की अपेक्षा हली, ये शब्द कम है ना, अनचि कहने के अपेक्षा अगर हम हली कहते हैं तो यहाँ कम मात्राएं है ना। व्याकरण में क्या होता है, आधी मात्रा भी अगर कम हो सके तो वो कम करते हैं पाणिनि आचार्य जी, या फिर कोई भी अच्छा वैयाकरण जो होगा वो कम से कम शब्दों में अपनी बात को लिखना चाहेगा। ये वैयाकरणों का एक गुण होता है ना, अल्प शब्दों में कहना चाहता है। तो अगर हमको यहाँ पर्युदास अर्थ ही लेना होता तो हम हलीचा ही कहते, डायरेक्ट कहते, हल परे रहते। अच से भिन्न हल परे रहते, ऐसे घुमा के कहने की क्या जरूरत थी। तो इससे भी ये आता है कि पाणिनि जी जो है वो गौरवग्रस्त पक्ष वैसे रखते नहीं है। तो हलीचा इन्होंने कहा नहीं, इसका मतलब है कि कुछ तो प्रयोजन है अनचि कहने में। तो वो प्रयोजन जो है वो यही है कि यहाँ पर्युदास अर्थ न लिया जाए न का, अपितु प्रसज्य प्रतिषेध यही अर्थ लिया जाए। इदानीं स्पष्टं वा? कश्चन प्रश्नः अस्ति पृच्छन्तु। अग्रिमं सूत्रमस्ति अस्माकम्, एतावता किं जातं, सु ध ध य उपास्य। तो यदा तो द्वित्वघटितं रूपं न भवति, जब धकार दो धकार नहीं होते, यदा धकारद्वयं न भवति तदा तो वर्ण सम्मेलनेन शुद्ध्युपास्यः इति रूपं भवति। किन्तु यदा धकारद्वयं जातं ततः परमपि काचित् प्रक्रिया अवशिष्टा भवति। सा प्रक्रिया पूर्यते झलां झष् झषि इति सूत्रेण।
झलाम, झष, झषि। अस्तु, तो झलाम, झलाम इत्यत्र षष्ठी बहुवचनम् अस्ति। झलाम इत्यत्र षष्ठी बहुवचनम् अस्ति। पुनः झष, झष इति प्रथमा एकवचनान्तं रूपं, झषि इति सप्तम एकवचनान्तं रूपम्। तो अत्र अस्माकं पार्श्वे षष्ठ्यन्तं पदमपि अस्ति, सप्तम्यन्तं पदमपि अस्ति। तो षष्ठ्यन्तं पदं दृष्ट्वा षष्ठीस्थाने योगा इति सूत्रम् आगच्छति। अस्माभिः पूर्वमपि चर्चितं खलु, यत्र षष्ठ्यन्तं पदं तत्र षष्ठीस्थाने योगा इति सूत्रम् आयाति। तो झलां स्थाने, अत्र स्थाने इत्यस्य योगा भवति। तो अस्माकं स्थाने भवति झल् इति आयाति। पुनः झष, झषि पश्यामः। पुनः झषि इति सप्तम्यन्तं पदं दृष्ट्वा का परिभाषा आयास्यति? कश्चन वदेत् स्वेच्छया। निर्दिष्टे पूर्वस्य। आम्, तस्मिन् निति निर्दिष्टे पूर्वस्य। बहु सुन्दरम्। तो अस्य पुनः भविष्यति झसि परे, अथवा झस् से अव्यवहित पूर्वस्य इत्यर्थः। झसि परे इति सामान्येन अर्थः क्रियते, परार्थः इत्युक्ते अव्यवहित पूर्व इति कुर्वन्तु। अत्र किं कृतम्? अत्र तु स्पष्टं लिखितम्। अव्यवहितस्य पूर्वस्य इति आयास्यति परिभाषा बलेन। पुनः झष अस्ति, तो अस्माकं झल् इति स्थाने अस्ति। तो स्थाने अयं झलां झष झषि इत्यत्र स्थाने अयम् आदेशः और पुनः झषि इति अयं खण्डः निमित्तखण्डः। अस्तु, तो अत्र स्पष्टं किमर्थं लिखितम्? अत्र पुस्तके भवन्तः पश्यन्ति चेत् झलां झष झषि स्पष्टम् इति लिखितं, केवलम् अर्थोल्लेखः न कृतः। यतोहि अत्र सूत्रे यानि पदानि सन्ति तेभ्यः अस्माकम् अर्थलाभः भवति, क्वचिदपि अनुवृत्तिः न भवति, पुनः अत्र विपरिणामादिकं न भवत्येव प्रायः। तो झलाम् इति षष्ठ्यन्तं दृष्ट्वा षष्ठीस्थाने योगः आयाति। पुनः अस्य अर्थः भवति झलां स्थाने। का अर्थः इत्युक्ते झल् प्रत्याहारस्थ वर्णानां स्थाने किं भवति? झल् प्रत्याहारस्थ, अहं न लिखामि, भवन्तः लिखन्तु यदि इच्छन्ति चेत्। झल् प्रत्याहारस्थ वर्णानां स्थाने किं भवति चेत् झष् भवति। झष् भवति कदा भवति चेत् झषि, झष् यदा अव्यवहितम् उत्तरं भवति। झष् यदा अव्यवहितम् उत्तरं भवति, कि उसके अव्यवहित उत्तर में जब झष् हो तब ऐसे झल् प्रत्याहार वाले वर्ण को झष् हो जाता है, ये अर्थ आता है। या फिर इसको ऐसे भी कहते हैं कि झस् से अव्यवहित एतत् अस्माकं कंडीशन किं जातम्? एतत् कुर्मः। झल् भवेत्, झल् प्रत्याहारस्थ वर्णः भवेत्, पुनः झष् भवतु, झष् प्रत्याहारस्थ वर्णः भवतु, तो झलः स्थाने झष् भवति। तो एनं वयम् एवं वक्तुं शक्नुमः खलु कि झल् के बाद जब झष् हो, झल् के अव्यवहित उत्तर जब झष् हो तो झल् के स्थान पर झष् होता है। इति अस्ति अस्माकं झल् प्रत्याहारस्थ वर्णानाम् अव्यवहितम् उत्तरं यदा वदन्तु। तो
एनं वयम् एवं वक्तुं शक्नुमः झल प्रत्याहारानन्तरं झष् प्रत्याहारस्थ वर्णः चेत् झलः स्थाने झष् भवति। एनम् एवं वक्तुं शक्नुमः वा झष् से अव्यवहित पूर्व जब झल हो, हाँ, झष् से अव्यवहित पूर्व जब झल हो तो ऐसे झल को जश होता है। ऐसे झल को जश होता है, ठीक। किंतु पश्यन्तु तर्हि एनं पूर्वम् एतस्य उदाहरणं पश्यामः, पुनः अहं किञ्चित् एतस्य विषये वदिष्यामि। तो अर्थः स्पष्टः वा? झषव्यवहित पूर्वत्व विशिष्टस्य अयमेव कथम् उच्यते इत्युक्ते ये तथा लेखितुं शक्नुवन्ति ते सरलया भाषया लिखन्तु, अथवा एनमेव वयं वक्तुं शक्नुमः झषव्यवहित पूर्वत्व विशिष्टस्य झलः स्थाने जश् भवति, झलां स्थाने जश् भवति इति वक्तुं शक्नुमः। तो हमको चाहिए झल से अव्यवहित उत्तर झष् होना चाहिए। पश्यामः तर्हि झल प्रत्याहारे के वर्णाः आगच्छन्ति। झल प्रत्याहारे सामान्येन पश्यामः चेत् झ भय इत्यस्य झ इत्यतः शशर हल हल इत्यस्य लकार पर्यन्तं झल प्रत्याहारः भवति। तो झल प्रत्याहारे प्रायः वर्गाणां चतुर्थाक्षरः, तृतीयः अक्षरः, प्रथमश्च, पुनः शकारत्रयं श त पुनः ह इत्येते वर्णाः आगच्छन्ति खलु, वक्तुं शक्नुमः। पुनः झष प्रत्याहारे भवन्तः लिखित्वा पश्यन्ति चेत् अहं वर्गव्यवस्थां पूर्वं द्वितीयकक्षायां प्रायः चर्चितवती आसम्, अथवा प्रथमकक्षायामेव। तो सा वर्गव्यवस्था अस्माभिः स्मरणीया। तो झल प्रत्याहारे प्रायः एतत् चतुर्थाक्षर वर्गाणां चतुर्थः, तृतीयः, प्रथमः एतत् श श स हकारश्च आयाति। पुनः झष आं वदन्तु किमिति? तृतीयः अपि आयाति, शोभनं। हाँ, सम्यक्, इदानीं सम्यक् अस्ति। चतुर्थः, तृतीयः, द्वितीयः, प्रथमः क्षन्तव्याहम्। पुनः श श स ह। तो एवम् एव झष प्रत्याहारे के वर्णाः आगच्छन्ति चेत् वर्गाणां तृतीयः, चतुर्थाक्षरः च। सम्यक् अस्ति जी। तो यदा वर्गाणां चतुर्थ, तृतीय, द्वितीय, प्रथमाक्षरानन्तरम् अथवा श श श ह इनके बाद जब वर्गों के तीसरे चौथे अक्षर हों तो इनके स्थान पर हमको जश करना है। जलः स्थाने किं भवति तर्हि जश भवति, जश। तो अत्र पश्यामः, पूर्वं पुनः विचारयामः। अत्र पश्यामः सु ध ध य उपास्य इति अस्ति खलु। तो अत्र अयं धकारः झल प्रत्याहारे आगच्छति न वा? वर्गस्य चतुर्थाक्षरः झल प्रत्याहारे आगच्छति न वा? आगच्छति। तो अयं झल। पुनः धकारः झष् प्रत्याहारे आगच्छति न वा? झष् प्रत्याहारे वर्गाणां तृतीयः, चतुर्थः च झटिति स्मरणं करणीयम्। तो अयं ध इति झष् प्रत्याहारे आगच्छति न वा? आगच्छति। लेखनं कृत्वा आम्, आगच्छति। तो झल प्रत्याहारस्थ वर्णानन्तरं झष् प्रत्याहारस्थ वर्णः अस्ति। तो अत्र धकारस्य स्थाने अस्माभिः जश् करणीयम्। जश् करणीयं धकारस्य स्थाने। तो अस्य दकारः भवति। धकारस्य किं भवति? दकारः। तो किं रूपं निष्पद्यते अत्र? अस्य धकारस्य दकारः भवति। तो रूपम् अस्माकम् अयम् आगच्छति। पश्यन्तु। सु द ध य
रूपास्य इति रूपम् अस्माकं जातम्। एतदेव प्रायः अत्र लिखितं खलु झलां झष् झषि स्पष्टम् इत्युक्ते अस्य अर्थः स्पष्टः अस्ति। सूत्रस्य पदैः एव अस्माभिः अस्य अर्थः द्रष्टुं शक्यः। पुनः लिखितम् इति पूर्वधकारस्य दकारः इति इत्युक्ते इति सूत्रेण पूर्वधकारस्य इत्युक्ते अयं पूर्वधकारः अस्ति, धकारस्य द्वित्वं जातम् आसीत्, तो अयं पूर्वधकारः, पूर्वधकारस्य दकारः, तो जश्करणानन्तरं पूर्वधकारस्य दकारः भवति चेत् सुदधय उपास्यः इति जायते। इदानीम् अयं विचारविषयः यत् झलां झष् झषि, अत्र किम् अस्ति, अत्र झल् प्रत्याहारे कति वर्णाः आगताः पश्यामः। चतुर्विंशतिः। पश्यामः। झल् प्रत्याहारः अस्ति अस्माकं, तो वर्गाणां चतुर्थः, तृतीयः, द्वितीयः, प्रथमः, पुनः श श स ह, तो एवं प्रकारेण पंच पंच सर्वेषां भवति खलु, अस्ति खलु, तो एवं प्रकारेण चतुर्विंशतिः। चतुर्विंशतिः अस्माकं स्थाने अस्ति, यस्य स्थाने आदेशः करणीयः। पुनः आदेशः अस्माकं कति अस्ति चेत् आदेशः अस्माकं जश्, कः आदेशः अस्ति, जश्। जश् प्रत्याहारे वर्गाणां तृतीयः अक्षरः एव केवलम् अन्तर्भवति, तो एते पंच भवन्ति। वर्गाणां तृतीयः ज ब ग ड द, एते वर्गाणां तृतीयः। तो अत्र अस्माकं स्थानिनां संख्या चतुर्विंशतिः, पुनः आदेशस्य संख्या पंच। तो कस्य स्थाने कः आदेशः भवतु इत्यस्य निश्चयः कथं भविष्यति। वयं यः पठितवन्तः आसन्, सूत्रं वदन्तु कृपया, किं सूत्रम् अत्र आयास्यति, स्थानेन्तरतमः। बहु सुन्दरम्, अत्र स्थानेन्तरतमः इति सूत्रम् आयास्यति। तो स्थानेन्तरतमः इति सूत्रम् आयास्यति। पूर्वं तो अत्र वयं पश्यामः, स्थानेन्तरतमः किं भवति, तत्र आन्तर्यं कतिविधम् उक्तम्, आन्तर्य कितने प्रकार, चतुर्विधम्। चतुर्विधम्। किं च तत्, नाम वदन्ति वा तस्य, स्थानकृतं, गुणकृतं, प्रमाणकृतं, अर्थकृतं। बहु सुन्दरम्। तो अत्र अस्माकं आन्तर्यं चतुर्विधं भवति। एनं दृष्ट्वा स्थानेन्तरतमः इति सूत्रम् आगतम्। अत्र आन्तर्यं स्थानकृतं भवति, अर्थकृतं भवति, प्रमाणकृतं भवति, गुणकृतं भवति। स्थानकृतम् आन्तर्यं किं भवति, कश्चन वदेत् स्वेच्छया। उच्चारणस्थानं महोदय। उच्चारणस्थानं भवति। अस्तु, तर्हि झल् वर्णानां पुनः जशां वयम् उच्चारणस्थानं पूर्वं मेलयामः। अस्तु, एतद् वदन्तु पूर्वं। तो स्थानकृतम् अत्र आन्तर्यं सम्भवति, पुनः अर्थकृतम् आन्तर्यम् अत्र सम्भवति न वा। अर्थकृत आन्तर्य यहाँ हो सकता, अर्थकृतम् आन्तर्यं किं भवति, प्रयत्न नहीं, अर्थकृतम् इत्युक्ते शब्दार्थः। अर्थकृत, आम, उसका जो अर्थ, आम, स्थानिनः यः अर्थः स एव अर्थः आदेशस्य भवतु। अयम् एव अर्थकृतम् आन्तर्यम् अस्ति। तो अर्थकृतम् अत्र प्रायः न सम्भवत्येव, यतोहि वर्णानां स्वतन्त्ररूपेण अर्थः प्रायः न भवति हल् वर्णानां। पुनः प्रमाणकृतम् आन्तर्यं किं भवति, मात्राकृतम्।
तो किन्तु प्रमाणकृतम् आन्तर्यं सर्वेषां झलवर्णानां सर्वैः झषवर्णैः सह समानम् एव अस्ति, यतोहि अत्र झल् प्रत्याहारेऽपि व्यञ्जनानि एव आगच्छन्ति, पुनः झष् प्रत्याहारेऽपि व्यञ्जनानि एव। व्यञ्जनस्य कति मात्रा भवति? अर्धमात्रा भवति। तो सर्वेषाम् आम् सर्वेषाम् अर्धमात्रा एव अस्ति, अतः मात्रा प्रमाणकृत आन्तर्येण अस्माकं कार्यं न चलिष्यति, यतोहि सर्वेषां समानता एव अस्ति। तो प्रमाणकृतम् आन्तर्यम् अत्र न स्वीकरणीयम्। पुनः गुणकृतम् आन्तर्यं वयं पश्यामः। गुणकृतं किं भवति? वदन्तु कृपया। प्रयत्न। आम्, प्रयत्नकृतम् आन्तर्यम् एव गुणकृतम् आन्तर्यम् इत्युच्यते। तो अत्र यदि वयं प्रयत्नं मेलयामः चेत् तृतीयाक्षरस्य संवारनाद घोष पुनः अल्पप्राणः एव भवति, किन्तु अत्र तु प्रथमाक्षरोऽपि अस्ति, द्वितीयाक्षरोऽपि अस्ति, तृतीयः चतुर्थः अपि अस्ति। अत्र विवार श्वास घोषयुताः घोषप्रयत्नवान् अपि स्थानी अस्ति खलु। तो अतः गुणकृत आन्तर्येणापि अस्माकं कार्यं न चलिष्यति। तो अस्माभिः स्थानकृतम् आन्तर्यं द्रष्टव्यम्। इदानीं पश्यामः झष् ज ब ग ड ड सन्ति। जकारस्य उच्चारणस्थानं किम्? तालु। बहु सुन्दरं। कथम्? इचु यशानां तालु। तो तर्हि अत्र वर्गस्य प्रथम द्वितीय तृतीय चतुर्थाक्षरः भवति। तो अस्य वर्गस्य प्रथम द्वितीय तृतीय चतुर्थाक्षरं स्वीकुर्मः, यतोहि च वर्गस्य तालुस्थानमेव खलु। तो च छ ज झ। पुनः अस्माकं पार्श्वे वर्गातिरिक्तं के वर्णाः? अत्र वर्गाणां 1 2 3 4, पुनः श श स ह। अत्र तालुस्थानिकम् अस्ति किंचित? तालुस्थानी है इनमें से कोई? इनका उच्चारण स्थान? हाँ, तो शकार। आम सत्यम। तो श इत्यपि स्वीकरिष्यामः। ज झ पुनः श। अस्तु। तो यदा च छ ज झ शकारानन्तरं पुनः झष प्रत्याहारस्थवर्णाः भविष्यन्ति। अस्माकं एकं कंडीशन एतदागतं, च छ ज झ श के बाद जब झष होगा तो उसके स्थान पर ज आदेश होगा। प्रथमम् अस्माकम् एतदागतम्। झष। तो एतेषां स्थाने जकारादेशः। अस्तु। पुनः पश्यामः बकारस्य उच्चारणस्थानं किम्? ओष्ठौ। आम्, ओष्ठौ। बकारः अस्ति, व नास्ति। वकारस्य दन्तोष्ठौ, बकारस्य ओष्ठौ, यतोहि उपपद्मानीयानाम् ओष्ठौ। प फ ब इत्यत्र ब आयाति, व इत्यस्य दन्तोष्ठं व नास्ति। व तु यर लव अन्तस्थेषु आयाति खलु ओष्ठौ। अस्तु। तो अत्र के वर्णाः आगच्छन्ति स्वयं वदन्तु कृपया। अस्य वर्गस्य प्रथम द्वितीय तृतीय चतुर्थः लेखनीयः। वदन्तु। फ फ ब भ। एतत् लिखित्वा द्रक्ष्यन्ति न झल्, तो स्वयमेव ज्ञास्यते एते एव वर्णाः आगच्छन्ति। फ फ ब भ। पुनः श श स ह। एतेषु एतत्तु गतम् अस्माकं। पुनः एतेषु ओष्ठस्थानीयम् अस्ति किमपि? ओष्ठ स्थान है किसी का?
अस्ति वा? फ ब भ एतेषु नास्ति। हा, पुनः स श ह इत्येतेषु ओष्ठस्थानं कस्यापि नास्ति। तो अस्माकं द्वितीयः एषः आगतः। अरे एतत् न चलत्येव। अस्तु, एतद् आगतं प फ ब भ। एतस्य स्थाने ब इति आदेशः भविष्यति। कदा? यदा झष् परे भवति चेत्। पुनः ग इत्यस्य उच्चारण स्थानं किम्? कण्ठः। हा, कण्ठः। तो पुनः झल् प्रत्याहारे के वर्णाः आयास्यन्ति वदन्तु कृपया। अस्य वर्गस्य आम् क ख ग घ। पुनः एतेषु कश्चन वर्णः आयास्यति हकारः। बहु सुन्दरम्। हकारः आम्, सम्यक्। तो क ख ग घ ह अनन्तरं झष् भवति चेत् आदेशः ग एव भविष्यति। अस्तु, पुनः ड इत्यस्य उच्चारणस्थानं किम्? मूर्धा। बहु सुन्दरम्। मूर्धा स्थानीय वर्णाः के अत्र? ट ठ ड ढ पुनः श। अस्तु, तो एतदनन्तरं यदा झष् भवति तदा झष् आदेशः। पुनः द इत्यस्य उच्चारणस्थानं किम्? दन्ताः। बहु सुन्दरम्। आम्, दन्तस्थानीयाः के सन्ति? एतेषु वदन्तु। थ थ द ध। पुनः अत्र एतेषु अस्ति कश्चन। एतद् गतं। अस्तु, तो त थ द ध स अनन्तरं झष् वर्णः भवति चेत् झष् आदेशः एतत् द आदेशः भविष्यति। तो अत्र धकारः आगच्छति खलु। अत्र एव धकारस्य स्थाने दकारः आदेशः। सुधधय उपास्य इत्यत्र धकारस्य स्थाने दकारादेशः। अस्तु, स्पष्टं खलु? कश्चन प्रश्नः अस्ति? एकः विषयः मया एतस्य विषये वक्तव्यं। झलां झष् झषि इति सूत्रमस्ति। एतस्य अस्माभिः ज्ञातं कदा कदा कः कः आदेशः भवति। किन्तु एकम् इतोपि सूत्रमस्ति अस्माकं व्याकरणशास्त्रे। झलां झषो अन्ते। झलां झषो अन्ते, तेन पदान्ते झलां झष् आदेशः क्रियते। तत्र अनन्तरं किमपि न अपेक्षितं भवति। इदानीम् एतदर्थं ज्ञापयामि, यतोहि तत्र एतत् पृथक् पश्यामः, तत् पृथक् पश्यामः चेत् अस्माकं प्रायः तथा कोरिलेशन् न भवति। अतः तत् किञ्चित् चर्चयामः। पुनः श्वः चर्चयिष्यामः अग्रिमं विषयं। तो झलां झष् झषि इति स्पष्टम् अस्ति। अस्य उदाहरणानि वयं श्वः द्रक्ष्यामः। तो किन्तु एकं सूत्रम् अस्ति। झलां इदं सूत्रम् आसीत्। झलां झष् झषि। पुनः एकं सूत्रम् अस्ति। झलां झषो अन्ते। अनेनापि झल् इत्यस्य स्थाने झष् एव क्रियते। अनेन सूत्रेणापि झल् इत्यस्य स्थाने झष् एव क्रियते। किन्तु एतत् किं करोति? द्वयोः पार्थक्यम् अस्ति। एतत् पदान्ते, अत्र पदस्य अधिकारः आयाति। तो पदस्य अन्ते, पदान्ते एव
अयं पदान्ते विद्यमानस्य झलः स्थाने जश् आदेशं करोति। झलां जशो अन्ते इति। पुनः एतस्य कृते पदान्तं न अपेक्षितम्। झलां जश् झषि इति वयम् इदानीं दृष्टवन्तः। तो पश्यन्तु, सु ध ध य इति आसीत् अस्माकं सु ध ध य। तो अत्र ध इत्यस्य स्थाने अस्माभिः द इति आदेशः कृतः खलु, कृतः। तो अत्र पदान्तः नास्ति, पदान्त धकारः नास्ति, मध्ये एव धकारः अस्माभिः प्राप्यते। तो बीच में ही हमको धकार मिलता है, पदांत धकार नहीं है। तो जब भी हमको बीच के किसी झल को जश करना हो, पद के बीच के या फिर पद के अंत में वो झल नहीं है जब, और तब अगर जश्न की स्थिति उत्पन्न हो रही है तो झलाम जश झषि लगेगा। लेकिन अगर पदांत झल है और उसको जैसे झषि परे, झलां जश भवति झषि परे। एतस्य उदाहरणम् अहं श्वः वदिष्यामि। द्वयोः अपि प्रायः। तो झलां जश झषि इत्यस्य वयं दृष्टवन्तः। झलां जशवन्ते इति यदस्ति, पदान्ते विद्यमानं यदा झलवर्णः भवति तदा तस्य स्थाने जश अनेनैव क्रियते। एतस्य किञ्चित् द्रष्टुं शक्नुमः, यद्यपि प्रायः अहम् उदाहरणं संकलय्य श्वः दर्शयिष्यामि। तो पदान्ते झलां जश अनेन क्रियते। एतस्य कृते झष के बाद झल को सिर्फ ये जश करता है। पदांत में अगर झल है तो उसको जश कर देता है। हाँ, तो वाक क को ग प्रायः अनेनैव भवति। वाक ईशः अस्ति खलु, वाक ईशः भवति। हाँ, एतस्य उदाहरणं भवति। वाक् ईशः अस्ति, तो अत्र वाचाम् ईशः एवं समासः भवति। तो वाक् इत्यपि पदम् अस्ति। तो अत्र ककारस्य वागीशः वयं वदामः चेत् अत्र ककारस्य स्थाने गकारः एव भवति इति वयं दृष्टवन्तः। ककारः झल् अस्ति, अस्य स्थाने जश् ग एव भविष्यति। तो अयं पदान्त झल् अस्ति। अनंतरम किमपि अस्ति न वा अस्ति तन्न अपेक्षितम अस्माभिः। हाँ, इसके बाद क्या है नहीं है वो हमको नहीं देखना है, पर पद के अंत में जब झल होगा तो जश करना है। ऐसा जब होगा तो ये झलाम जशो अंते कहता है, इसको पदांत झल चाहिए, किंतु झलाम जश झषि को पदांत झल नहीं चाहिए। इदानीं वयं चर्चितवन्तः आसन् संहिता कुत्र कुत्र भवति इति। तो अस्माभिः उक्तम् आसीत् एक पदे संहिता नित्या, धातुपसर्गयोः कार्ये संहिता नित्या, पुनः एतत् समास कार्ये संहिता नित्या। तो यत्र नित्या संहिता तत्रैव संधि कार्यं भवति खलु। संहिता संधि इत्यनयोः पर्यायः अस्माभिः उक्तः आसीत्। तो एक पदे यत्र संहिता तत्रैव एतस्य प्रवृत्ति भविष्यति, झलां जश झषि इत्यस्य। यतो हि तभी हमको तदानीम एव पद निष्पत्तिः न भवति। तदा एक पदे संहिता यदा भवति तदा पद निष्पत्तिः नास्ति, अतः पदांत झल न भविष्यति। तदा पुनः धातु उपसर्ग कार्ये यदा संहिता, धातु उपसर्ग कार्य में जब संहिता होगी तो उपसर्ग भी स्वतंत्र रूपेण पद होता है, और धातु तो उपसर्ग की जो पद संज्ञा होती है, तो उपसर्ग में जब अगर हमको झल को जश करना होगा तो ये हमारा झलाम जशो अंते से ही होगा। और जब भी समास में हमको झल को जश करना है तो झलाम जशो अंते से ही प्रायः होगा, जब भी वो पदांत में विद्यमान होगा। अब पद के मध्य वाले उदाहरण अभी तक तो दृष्टिपथ में नहीं आए हैं, पर आएंगे तो उसकी चर्चा हम करेंगे। किंतु श्वः अस्माभिः झलाम जशो अंते इत्यस्य अन्यानि उदाहरणानि द्रक्ष्यन्ते। पद निर्माण काले कदा कदा झल इत्यस्य स्थाने जश जातः पुनः झषि परतः, तत् अस्माभिः श्वः द्रक्ष्यते। इदानीं कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु कृपया।